ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये चतुर्दशं दशकं कपिलावतारः वर्णनम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कज सम्भवाङ्गजन्मा निजमन्तरम् अन्तरायहीनं चरितं ते कथयन् सुखं निनाय। समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे। गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय। स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या। भवदीरित नारदोपदिष्टः समगात् कर्दमम् आगतिप्रतीक्षं मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ। भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादं। स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः। वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवात्सीत्। निजभर्तृगिरा भवन्निषेवा निरतायामथ देव देवहूत्यां। कपिलस्त्वम् अजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां। वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वम् उपादिशन् जनन्यै। कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्। ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये चतुर्दशं दशकं समाप्तम्।